वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शरदा शरदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। ओम गं गणपतये नमः। सद्गुरवे नमः। श्री महासरस्वत्यै नमः। ओम द्रां दत्तात्रेयाय नमः। श्री रेणुका सहस्रनाम स्तोत्रं प्रारम्भम्। अथ श्री रेणुका तन्त्रान्तर्गतं श्री रेणुका सहस्रनाम स्तोत्रम्। श्री गणेशाय नमः। श्री रेणुकायै नमः। गिरिपृष्ठे समासीनं शङ्करं लोकशङ्करं प्रणतः परिपप्रच्छ संशयस्थः षडाननः। स्कन्द उवाच। तात सर्वेश्वरस्त्वं हि सर्वज्ञः सर्वभावनः कथयस्व प्रसादेन रहस्यं सकलार्धदम्। विजयः संकटे घोरे निर्विघ्नं बलमुत्कटम् अन्येऽपि वाञ्छितार्थाश्च सिद्ध्यन्त्यासु विनाश्रमम्। शङ्कर उवाच। साधु पृष्ठं महाबाहो संशयो मास्तु मास्तु ते यदनुष्ठानमात्रेण सर्वान् कामान् अवाप्स्यसि। कस्यचिन्न यदाख्यातं तद्रहस्यं वदाम्यहं स्तोत्रं सहस्रनामाख्यं रेणुकायास्तु सिद्धिदम्। सद्यः प्रत्ययकामस्त्वं शृणु षण्मुख भक्तितः। सर्वदेवाश्च वेदाश्च क्षीणवीर्या युगे युगे क्षीणफलदात्रीयं त्रिसत्यं मम भाषितम्। सर्वदेवमयी देवी रेणुका कामदार्चिता पुरदाहे मया ध्याता तथैव गरलासने विष्णुना सागरोन्माथे ब्रह्मणा सृष्टिकर्मणि। गोत्रभेदे मघवता जगती धारणे हिना कामेन शम्बरवधे रत्या तत्प्राप्तये पुनः गणाधीशेन सततं विघ्नवारणकर्मणि किं वत्स बहुनोक्तेन हैमवत्या मदाख्यया ध्यात्वा सर्वार्धदा सा हि सर्वलोकैकसंश्रया। महत्कार्योद्यतैरन्यैः बहुभिश्चिन्तिता शिवा धर्मार्थकाममोक्षार्थमवाङ्मनसगोचरा तस्या एव प्रसादातां स्तौमि नामावलिच्छलात् ऋष्यादिकं च संक्षेपात् कथयामि षडानना। त्र्यम्बकश्च ऋषिः पुरोक्तोऽनुष्टुप् छन्दः प्रकीर्तितम्। एकवीरा महामाया रेणुका दैवतं स्मृतम्। सर्वपापक्षयद्वारा प्रीत्यै देव्या मुहुर्मुहुः सर्वाभीष्टफलप्राप्तौ विनियोग उदाहृतः। रेणुका राममातेति महापुरनिवासिनी एकवीरा कालरात्रिरेकला नामभिक्रमात् अङ्गुष्ठादिकरन्यासो हृदयादिषडङ्गकम्। चतुर्ध्यन्तैर्नमोऽन्तैश्च प्रणवादिभिराचरेत्। अस्य श्रीरेणुका सहस्रनामस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः श्रीरेणुका देवता अनुष्टुप् छन्दः सर्वपापक्षयद्वारा श्रीजगदम्बा रेणुका प्रीत्यर्थं सर्वाभीष्टफलप्राप्त्यर्थं च जपे विनियोगः। अथ न्यासः। श्रीरेणुकायै नमः। अङ्गुष्ठाभ्यां नमः। ॐ राममात्रे नमः। तर्जनीभ्यां नमः। ॐ महापुरवासिन्यै नमः। मध्यमाभ्यां नमः। ॐ एकवीरायै नमः। अनामिकाभ्यां नमः। ॐ कालरात्र्यै नमः। कनिष्ठिकाभ्यां नमः। ॐ एकलायै नमः। करतलकरपृष्ठाभ्यां नमः। एवं हृदयादि। ॐ रेणुकायै नमः। हृदयाय नमः। ॐ राममात्रे नमः। शिरसे स्वाहा। ॐ महापुरवासिन्यै नमः। शिखायै वषट्। ॐ एकवीरायै नमः। कवचाय हुं। ॐ कालरात्र्यै नमः। नेत्रत्रयाय वौषट्। ॐ एकलायै नमः। अस्त्राय फट्। ध्यानम् ध्यायेन्नित्यमपूर्ववेषललितां कन्दर्पलावण्यदां देवीं देवगणैरुपास्य चरणां कारुण्यरत्नाकराम्। लीलाविग्रहिणीं विराजितभुजां। सच्चन्द्रहासादिभिः भक्तानन्दविधायिनीम् प्रमुदिताम् नित्योत्सवाम् रेणुका। रेणुका रामजननी जमदग्निप्रिया सती एकवीरा महामाया कालरात्रिः शिवात्मिका महामोहा महादीप्तिः सिद्धविद्या सरस्वती योगिनी चन्द्रिका सिद्धा सिद्धलक्ष्मीः शिवप्रिया कामदा कामजननी मातृका मन्त्रसिद्धिदा मन्त्रसिद्धिर्महालक्ष्मी मातृमण्डलवल्लभा चन्द्रिका चन्द्रकान्तिश्च सूर्यकान्तिः शुचिस्मिता योगेश्वरी योगनिद्रा योगदात्री प्रभावती अनाद्यन्तस्वरूपा श्रीः क्रोधरूपा महागतिः मनःश्रुतिस्मृतिर्घ्राण चक्षुस्त्वग्रसनारसा मातृका पतिरुत्क्रोशा चण्डहासा महावरा महावीरा महासूरा महाचापारथस्थिता बर्हिपत्रप्रिया तन्वी बर्हिपत्रा चतुर्भुजा नादप्रिया नादलुब्धा त्र्यक्षरा मृतजीवनी अमृतामृतपानेष्टा सिन्धुपा पात्रशालिनी चण्डहासधरा सूरा वीराडमरुमालिनी शिरोधरा पात्रकरा वरदा वरवर्णिनी त्रिमूर्तिर्वेदजननी वेदविद्या तपोनिधिः तपोयुक्ता तपोलक्ष्मीः तपसः सिद्धिदा परा ललिता सात्विकी शान्ता राजसी रक्तदन्तिका एकला रेणुतनया कामाक्षी सत्परायणा ऐन्द्री माहेश्वरी ब्राह्मी वैष्णवी वडवानला कावेरी घनदा याम्या याम्याग्नेयी तनुर्निशा ईशानी नैऋतिः सौम्या माहेन्द्री वारुणी समा सर्वर्षिध्येयचरणा नृवारणा नरवल्लभा भिल्लीवेषधरा भिल्लीवरुवरालकमण्डिता शृङ्गीवादनसुरसा गुञ्जाहारविभूषणा मयूरपिञ्छाभरणा श्यामा नीलाम्बरा शिवा कालिका रेणुदुहिता शिवपूजा प्रियं वदा सृष्टिकृत्स्थितिकृत्क्रुद्धा पृथ्वी नारदसेविता संहारकारिणीन्द्राक्षी रक्षोघ्नी चन्द्रशेखरा हुं फट् वौ षट् वषड्रूपा स्वधा स्वाहा नमो मनुः सुषुप्तिर्जाग्रतिर्निद्रा स्वप्ना तुर्या च चक्रिणी तारा मण्डोदरी सीता हल्यारुन्धतिकादितिः भागीरथी च कावेरी गौतमी नर्मदा मही सरयूर्गौतमी भीमा त्रिवेणी गण्डकी सरी मानसं चन्द्रभागा च रेवा गङ्गा च वेदिका हरिद्वारं मातृपुरं दत्तात्रेयनिवासभूः मातृस्थादिसंस्थाना मातृमण्डलमण्डिता मातृमण्डलसम्पूज्या मातृमण्डलमध्यगा नानास्थानावताराध्या नानास्थानचरित्रकृत् कमलातुलजात्रेयी कोल्हापुरनिवासिनी मन्दाकिनी भोगवती दत्तात्रेयानुसूयका षट्चक्रदेवता पिङ्गा जमदग्नीश्वरार्थहृत् इडाख्या च सुषुम्नाख्या चन्द्रसूर्यगतिर्वियत् चन्द्रसूर्यसमाख्याता सर्वस्त्रीनिलया ध्वनिः समस्तविद्या तत्त्वज्ञा सर्वरूपा सुखाश्रया पुण्यपापेश्वरी कीर्तिर्भोक्त्री भोगप्रवर्तिनी जमदग्न्यस्य जननी कविशक्तिः कवित्वदा ह्रीङ्काराम्बा तमोरूपा क्लीङ्कारा कामदायिनी वाक्प्रदैङ्काररूपा च मुक्तिदौङ्काररूपिणी श्रीङ्काराखिलदानोका सर्वबीजात्मिकात्मभूः। जमदग्निशिवाङ्कस्था धर्मार्थकाममोक्षदा जमदग्निक्रोधहरा जमदग्निवचःकरी जमदग्नितमोहन्त्री जमदग्निसुखैकभूः जितवीरा वीरमाता वीरभूर्वीरसेविता वीरदीक्षाकरी शौर्य दीक्षिता सर्वमङ्गला कात्यायनी परिवारा कालकाला कलानिधिः अष्टसिद्धिप्रदा क्रूरा क्रूरग्रहविनाशिनी साकारा च निराकारा हङ्कारा कारणाकृतिः सम्मता विषमघ्नी च विषहन्त्री विशासना व्यालाभरणसंहृष्टा व्यालमण्डनमण्डिता अणुरूपा पराणुश्च सद्रूपा च महापरा ह्रस्वा ह्रस्वपरा दीर्घा परदीर्घा परात्परा अद्वयाद्वयरूपा च प्रपञ्चरहिता पृथुः स्थूलसूक्ष्मानिरीहा च स्नेहाञ्जनविवर्जिता ब्रह्मसूता महानिद्रा योगनिद्रा हरिस्तुता हिरण्यगर्भरूपा च परब्रह्मस्वरूपिणी ब्रह्मशक्तिः ब्रह्मविद्या विश्वबीजा निरञ्जना अतुला कर्मरूपा च श्यामला परिघायुधा नारायणी विष्णुशक्तिः अवाङ्मनसगोचरा घृतमारी पुण्यकरी पुण्यशक्तिरमाम्बिका रक्तबीजवधोद्रिक्ता रक्तचन्दनचर्चिता सुरक्तपुष्पाभरणा रक्तदंष्ट्राभयप्रदा तीक्ष्णरक्तनखारक्ता निशुम्भप्राणकृन्तिनी शुम्भप्राणनिहन्त्री च महामृत्युविनाशिनी सर्वदेव महाशक्तिः महालक्ष्मी सुरस्तुता अष्टादशभुजा चांसा दशदोर्दण्डमण्डिता निष्कलाष्टभुजा धात्री कल्पातीतमनोहरा कल्पनारहितार्च्याद्या दारिद्र्यवनदाहिनी कौस्तुभा पारिजाता च हाहादिरूपधारिणी तिलोत्तमाप्सरोरूपा नवनागस्वरूपिणी निधिरूपा समाधिस्था खड्गरूपा सेवस्थिता महिषासुरदत्ताङ्घ्रिः सिंहगा सिंहगामिनी त्रिशूलधारिणी प्रौढा बालमुग्धा सुधर्मिणी शङ्खभृच्चक्रभृत्पासा गदाभृत्पासमण्डिता कालशक्तिः कृपा सिन्धुर्मृगारिवरवाहना गणराजमहाशक्तिः शिवशक्तिः शिवस्तुता हरिप्रिया श्राद्धदेवी प्रधाना गुहरूपिणी गुहप्रीता गणेतप्रीता कामप्रीता गुहस्थिता सर्वार्थदायिनी रौद्री नीलागतिरलोलुपा चामुण्डा चित्रखण्डा च विश्वयोनिर्निरन्तरम् श्रावणी श्रमहन्त्री च संसारभ्रमनाशिनी संसारफलसम्पन्ना संसारमतिरुच्यगा उच्चासनसमारूढा विमानवरगामिनी विमानस्था विमानघ्नी वासेघ्नी कालनाशिनी कालचक्रभ्रमभ्रान्ता कालचक्रप्रवर्तिनी चेतना चापिनी भव्या भव्या भव्यविनाशिनी सिंहासनसुखाविष्टा क्षीरसागरकन्यका वणिक्कन्या क्षेमकरी मुकुटेशावनिस्थिता श्रुतिज्ञा च पुराणज्ञा स्मृतिज्ञा वेदवादिनी वेदवेदार्थतत्त्वज्ञा हिङ्गुला कालशालिनी इतिहासार्थविद्धर्म्या ध्येया हन्त्री शिशुप्रिया स्तन्यदा स्तन्यधारा च वनस्था पार्वती शिवा मेना मैनाकभगिनी सुरभिर्जलभूतडित्। सर्वबीजान्तरस्थात्री सकलागमदेवता। स्थलस्थला जलस्था च वनस्था वनदेवता। क्षयहन्त्री निहन्त्री च निरातङ्कामरप्रिया। त्रिकालज्ञा त्रिरूपा च लीला विग्रहधारिणी। समाधिः पुण्यधिः పుణ్యా పాపాజ్ఞాన వినాశిని. అంటే పాప అజ్ఞాన వినాశిని అన్నట్లుగా పాపాజ్ఞాన వినాశిని. దృశ్యా దృగ్విషయా దృష్టిః పాపహంత్రీ సమస్థితా. విరథారథనిష్ఠా చ వరూథరథ సంస్థితా. మధుకైటభహంత్రీ చ సర్వదేవ శరీరభృత్. త్రిపురా పుణ్యకీర్తిశ్చ నృపవస్య ప్రదాయిని. సాంఖ్య విద్యా త్రయీ విద్యా యోగ విద్యా రవిస్థితా. స్థావరా జంగమాక్షాంతిర్బలిశక్తిర్బలిప్రియా. మహిషాసుర నిర్నాశీ దైత్య సైన్య పరాంతకృత్. డమడ్డమరుడాంకారా వీరశ్రీర్జనదేవత. ఉద్గీతోద్గీతమర్యాదా క్షీరసాగరశాయిని. వీరలక్ష్మీర్వీరకాంతా శివదూతీ సనాతనీ. శక్రాది సంస్థుతా హృష్టా చండముండ వినాశిని. పంచవక్త్రైకరూపా చ త్రినేత్రావలిమోహిని. ధూమ్రలోచన నిర్నాశాహంకారోద్గారభాషిణి. ఏకమూర్తిః త్రిధామూర్తిః త్రిలోకానందదాయిని. భవానీ దశమూర్తిశ్చ పంచమూర్తిర్జయంతికా. దక్షిణా దక్షిణామూర్తిః అనేకైకాదశాకృతిః. ఏకచక్షురనంతాక్షి విశ్వాక్షి విశ్వపాలిని. చతుర్వింశతి తత్వాద్యా చతుర్వింశతి తత్వవిత్. సోహం హంసా విశేషజ్ఞా నిర్విశేషా నిరాకృతిః. యమఖండామృతకళా జయఖండా జయధ్వనిః. పాంచజన్య స్ఫురచ్చక్తిర్హనుమచ్చక్తిరాసికా. శీలాతరణశక్తిశ్చ రామశక్తిర్విరాట్టనుః. లంకా ప్రజ్వలనా వేలా సాగరక్రమణక్రమాత్. నరనారాయణ ప్రీతిర్లోకనీతిరఘౌఘకృత్. విపాశా పాశహస్తా చ విశ్వబాహు శ్రీలింగికా. ప్రాచీ ప్రతిచీ విదిశా దక్షిణా దక్షకన్యకా. శివలింగ ప్రతిష్ఠాత్రి శివలింగ ప్రతిష్ఠితా. అజ్ఞాననాశినీ బుద్ధిః తత్వవిద్యా సుచేతనా. ప్రకాశా స్వప్రకాశా చ ద్వయాద్వయవర్జితా. అసద్రూపా చ సద్రూపా సదసద్రూపశాలిని. కైలాస నిలయా గౌరీ వృషగా వృషవాహనా. సోమసూర్యాగ్నినయనా సోమసూర్యాగ్ని విగ్రహ. విషమేక్షర దుర్ధర్షా లంకాదాహకరీదితిః. వైకుంఠ విలసన్మూర్తిః వైకుంఠ నిలయా నిల. అమోమూర్తిః తేజోమూర్తిరమేయధీ. సూర్యమూర్తిః చంద్రమూర్తిః యజమాన శరీరిణి. ఆప్యమూర్తిరిలామూర్తిః నరనారాయణాకృతిః. విషయాజ్ఞాన భిన్నా చ విషయాజ్ఞాన నిర్వృతిః. సుఖవిత్ సుఖినీ సౌఖ్యా వేద వేదాంగ పారగా. సృక్సృవా చ వసోర్ధారా యాగశక్తిరశక్తిహృత్. యజ్ఞకృత్ ప్రాకృతిర్యజ్ఞా యజ్ఞరాగ వివర్ధిని. యజ్ఞభోక్త్రీ యజ్ఞభాగా సౌభాగ్యవరదాయిని. వ్యాపినీ దశ దిగ్బాహుః దిగంతా బలిదాయిని. కృపా విశ్వేశ్వరీ స్వంగా సాక్షీ కామదేవత. కామచార ప్రియా కామా కామాచార పరాయణ. చికిత్సా వేద విద్యా చ వైద్యమాతా మహౌషధిః. మహౌషధిరసప్రీతా వికరాలా కలాతిగా. మేఘశక్తిర్మహావృష్టిః. सुवृष्टिः शिवशर्मदा रुद्राणी रुद्रवदना रुद्रपूज्यान्नपूर्णिका अन्नदानरसान्नाद्या तृप्तिदा भोजनप्रिया कर्मपाशप्रदा पङ्क्तिः पाकशक्तिः पचिक्रिया सुपक्वफलदा वाञ्छा वाञ्छाधिकफलप्रदा सर्वयन्त्रमयी पूर्णा सर्वभूताश्रयाम्बिका ब्रह्मणी ब्रह्मशक्तिश्च चराचरविभाविनी चराचरगतिर्जैत्री लक्षा लक्षेश्वरार्धहृत् गुहशक्तिर्गणेशक्तिर्नारसिंही सहस्रदृक् सर्पमालोतरीया च सर्पसर्वाङ्गभूषणा वाराही च सहस्राक्षी कूर्मशक्तिः सुभालया शेषरूपा शेषशक्तिः शेषपर्यङ्कशायिनी वराहदंष्ट्रावलिधिः कामधीः काममोहिनी मायिनी चित्तसदना कामिकामप्रवर्धिनी सर्वलक्षणसम्पूर्णा सर्वलक्षणनाशिनी नादरूपा बिन्दुरूपा कृतकर्मफलप्रदा ध्रुवशक्तिः ध्रुवारोहा ध्रुवाटोपा ध्रुवार्धदा ध्रुवाकारोऽग्निहोत्राढ्या ध्रुवाचारा ध्रुवस्थितिः ध्रुवा ध्रुवमयी ध्रौव्या चिद्रूपानन्दरूपिणी हृद्रूपा बगला कृष्णा नीलग्रीवा कुधीहरा पवित्रदृष्टिः पावित्र्यकारिणी ऋषिवत्सला शिशुत्सङ्गधरा सङ्गा सङ्गरागप्रवर्धिनी निस्सङ्गा सङ्गबहुला चतुराश्रमवासिनी चतुर्वर्णपरिष्वङ्गा चतुर्वर्णबहिस्थिता निराश्रया रागवती रागिमानससंश्रया ब्राह्मणी राजदुहिता वैश्या शूद्रा परासुरा गृहाश्रमसमासीना गृहधर्मनिरूपिणी गृहधर्मा विषादग्नि ब्रह्मचर्यनिषेविणी वानप्रस्थाश्रमस्था च यतिधर्मा स्फुरत्तनुः संस्थितिः प्रलया सृष्टिः सर्गस्थित्यन्तखेलकृत् ज्ञानशक्तिः क्रियाशक्तिः छायाशक्तिरपूर्वकृत् नानावादविशेषज्ञा नानावादनिरङ्गता शून्यवादनिराकारा धर्मवादनिरूपिणी नवचण्डी क्रियाहेतुः सङ्कल्पा कल्पनातिगा निर्विकल्पा विकल्पाद्या सङ्कल्पा कल्पभूरुहो सृष्टिघ्नी च स्थितिघ्नी च विनाशघ्नी त्रिरूपभृत् अयोध्या द्वारका काशी मथुरा काञ्च्यवन्तिका विशोका शोकमातण्डी पाञ्चाली शोकनाशिनी शमनियमशक्तिश्च धर्मशक्तिर्जयध्वजा मुक्तिः कुण्डलिनी भुक्तिः विषदृष्टिः समेक्षणा कृपेक्षणा कृपार्द्राङ्गी कृपार्चिता कृपाश्रुतिः महापुराद्रिनिलया महापुरकृतस्थितिः अज्ञानकल्पनानन्ता प्रपञ्चकलनातिगा साम्यदृष्टिः देहपुष्टिः कृतसृष्टिः वृताखिला वेणुपुण्यपरिपाका योनिजावह्निसम्भव महापुरसुखासीना डमडमरुदर्पिता महापुरमहादेवी डमरुप्रीतिवल्गिता भद्रकाली पितृशक्तिर्ह्यालसा भुवनेश्वरी गायत्री च चतुर्वक्त्रा त्रिपुरा वीरवन्दिता यमाम्बा त्रिगुणानन्दा कैवल्यपददायिनी वडवा सदया भूस्था सकसर्गप्रवर्तिनी इन्द्रादिदेवजननी यालाम्बा कोलरूपिणी कुम्भदर्पहरा दोला दोला क्रीडनलालसा। शीतला विष्णुमाया च चतुर्वक्त्र नमस्कृता मातङ्गी विष्णुजननी प्रेतासन निवासिनी गरुत्मद्गमना लीला ब्रह्मास्त्रा ब्रह्मभूषिता सिद्धिः पाशुपतास्त्रा च नीलेन्दीवरलोचना रुक्मा शङ्कर जननी कर्मनासा च शाम्भवी त्रिगावा मनशक्तिश्च हिरण्यगर्भभूसुरा वाग्वादिनी च वर्णा च शङ्करार्धशरीरिणी दारुणा मोहरात्रिश्च भ्रमादिगणरूपिणी दीपिका क्रीडवरदा मोहिनी गरलासना कपर्दार्चित सर्वाङ्गी कपर्दाभरणप्रिया सावित्री भैरवी विघ्ना पीता पीताम्बर प्रभुः दशवक्त्रा नवद्याङ्गी त्रिंशल्लोचनभूषिता दशाङ्घ्रिर्दशदोर्दण्डा स्फुरद्दंष्ट्रातिभीषणा कर्पूरकान्तिवदना नीलबाहुरनुत्तमा ब्रह्मगेया मुनिध्येया ह्रीङ्कारा कामविग्रह षड्बीजा नवबीजा च नवाक्षरतनुः खगा दशार्णा द्वादशार्णाढ्या षोडशार्णा विबीजगा माला मन्त्रमयी जय्या सर्वबीजैकदेवता जपमाला च जयदा जपविघ्नविनाशिनी जपकर्त्री जपस्तोत्रा मन्त्रयन्त्रफलप्रदा मन्त्रावरणरूपैका यन्त्रावरणदेवता पद्मिनी पद्मपत्राक्षी शमी यज्ञाङ्गदेवता यज्ञसिद्धिः सहस्राक्षी सहस्राक्षपदप्रदा रेणुवशावताराढ्या महिषान्तकरी समेत ऋग्वेदा च यजुर्वेदा सामवेदा त्रयी परा अभिचारप्रियाथर्वा पञ्चतन्त्राधिदेवता अभिचारक्रिया शान्तिः शान्तिमन्त्राधिदेवता अभिचारोपशमनी सर्वानन्दविधायिनी अथर्वपाठसम्पन्ना लेखनी लेखकस्थिता भूमलेख्या वर्णशक्तिः सर्वशक्तिः प्रसिद्धिदा कीर्तिकामा कलाकामा कामाक्षी सर्वमङ्गला शूलेश्वरी कुशलघ्नी चिन्ताशोकविनाशिनी चिन्तादिदेवता भूतनायका नलकूबरी करालीत्यूर्ध्वकेशी च श्रीधरी च विनायकी कामेश्वरी च कौवेरी पद्मावत्याभिधा गतिः ज्वालामुखी च कौवेरी विजया मेघवाहना महाबला महोत्साहो महाभयनिवारिणी कामिनी शाङ्करी काष्ठा सहस्रभुजनिग्रह प्रभा प्रभाकरी भाषा सप्तास्वरथ संस्थिता अलकापुरसंस्थाना मृडानी विन्ध्यनिश्चला हिमाचलकृतक्रीडा पीडा पापनिवारिणी अर्धमात्राक्षरा सन्ध्या त्रिमात्रा भारती धृतिः वेदमाता वेदगर्भा कौशिकी त्र्यम्बका स्वरा अम्बालिका क्षुधा तृष्णा धूम्रा रौद्रा दुरत्यया पानपात्रकरा जातिः श्रद्धा वार्ता चिता स्थिता दुर्गाणी रक्तचामुण्डावृतिः सोमावतंसिनी शरण्यार्या दुर्गा परा सारा ज्योत्स्ना महास्मृतिः जगत्प्रतिष्ठा कल्याणी छाया तुष्टिश्च तामसी तृष्णा वाघीश्च नद्धा च गदिनी चक्रधारिणी लज्जा सहस्रनयना महिषासुरमर्दिनी भीमा भद्रा भगवती नवदुर्गा पराजिता मेघाष्टादशदोर्दण्डा दुर्गा कात्यायनी रतिः सर्वतः पाणिपादोरुर्भ्रामरी चन्द्ररूपिणी इन्द्राणी च महामारी सर्वतोक्षिशिरोमुखा। सप्ताधिसंश्रया सप्ता सप्तद्वीपाब्धिमेखला। सूर्यदीप्तिर्वज्रपङ्क्तिः पानोन्मत्ता च पिङ्गळा। सर्वज्ञा विश्वमाता च भक्तानुग्रहकारिणी। विश्वप्रिया प्राणशक्तिः अनन्तगुणनामधीः। सर्वकल्याणनिलया शारदा त्र्यम्बिका सुधा। अथ फलश्रुतिः। श्रीशङ्कर उवाच। दिव्यं नाम सहस्रं ते रेणुकायामयेरितम् सर्वकामसमृद्ध्यर्थमनेन भज षण्मुख। मुक्तिदो मुक्तिश्चापि भजतां कल्पपादपः। जयप्रदो विशेषेण नानेन सदृशो मनुः। पुरश्चरणमुद्दिष्टं सहस्रं नवकं शुभं। विजयार्थं विशेषेण प्रयोगं साधयेततः। हस्तयोर्भाजनं कृत्वा प्रसादं याचयेन्मुहुः। लब्धप्रसादो भक्तेभ्यश्चिन्तयेत् हृदि रेणुकाम्। भक्तितो योगिनी वृन्दं पूजयेतोषयेन्मुदा। तत्पात्रं पूरयेदन्नैः पूजयित्वोपचारकैः। शृङ्गिनादं समाकर्ण्य प्रार्थयेदुदयाशिषम्। सर्वेभ्यश्चाशिषो लब्ध्वा भुञ्जीत सह बान्धवैः। नानाजातिभवान् भक्तान् प्रीयतां रेणुकेति च। उत्सर्गादिप्रसादेन तोषयेच्छ मुहुर्मुहुः। दीपकाडमरुध्वानैः उदयोद्धामकीर्तनैः। गोदोह समये कुर्याद् गोदोहजमहोत्सवम्। जगदम्बामयं पश्यन् सकलं दृष्टिगोचरम्। दीपिकाडामरुत्साहं भक्तैः सह निशां नयेत्। अवर्षणे धराकम्पे संक्षोभे सागरस्य च। आवर्तनसहस्रेण निश्चिते जायते शुभम्। दुष्टोत्पाते महाघोरे सङ्कटे दुरतिक्रमे। अयुतावर्तनान्नूनमसाध्यमपि साधयेत्। निशीथे वा प्रदोषे वा जगदम्बालये शुचिः। नवरात्रं जपेद्यस्तु प्रत्यहं नवकारकम्। नामभिः पूजनं होमं प्रत्ययं कुरुते व्रती। प्रसन्नास्मै महामाया प्रत्यक्षं भवति ध्रुवम्। त्रिवारं नियतं जप्त्वा षण्मासं व्रतवान् शुचिः। दारिद्र्यार्णवमुत्तीर्य विपुलां श्रियमाप्नुयात्। विशेषसाधनं कुर्यात् पुरश्चर्यां पुनः सुधीः। साधयेत् सकलान् कामान् सत्वरं नात्र संशयः। पुष्पाजपायसतिलैर्हरिद्रा मधुचन्दनैः। नानापरिमळद्रव्यैः भक्तियुक्तो यजेन्मुदा। इदं पठति यो भक्त्या शृणुयाद्वापि नित्यसः। निर्विघ्नं लभतेऽभीष्टं जीवेच्छ शरदां शतम्। शुक्लपक्षे अथवा कृष्णे भूताथः षष्टिकादिनात्। साधकः साङ्गविधिना साधयेत् स्तोत्रमन्त्रवित्। ईशे शुक्लनवम्यन्तमारभ्य प्रतिपत्तिथिं। नवरात्रोक्तविधिना कलशं पूजयेन्मुदा। सङ्कटे सत्वरे कृत्ये विधिना वर्तयेत् स्थितिं। प्राप्नोति वाञ्छितं सद्यः सर्वविघ्नविनाशकृत्। घृतद्वीपद्वयं कृत्वा दक्षिणोत्तरभागयोः। नानाभोगोपचारैश्च तोषयेज्जगदम्बिकाम्। कुङ्कुमा अगरुकस्तूरी चन्दनाभिः अर्चयेत्। कुमारीं पूजयेत् भक्त्या ब्राह्मणांश्च सुवासिनीं। षड्रसैः स्वादुपक्वानैर्भोजयेच्च चतुर्विधैः। शक्तितो दक्षिणां दद्याद्वादशो ध्यानं गवादिकम्। वित्तशाठ्यं न कुर्वीत सर्वकार्यसमृद्धये। प्रणमेत् प्रणमेत् भक्त्या प्रोच्यतामुदयोस्त्वतिः। भूषितो मङ्गलस्नानैः स्वालेप्याम्बरमाल्यवान्। विभूष्याङ्गं कपर्दैश्च ज्वाल्य घृतदीपिकाम्। यद्यदारभ्यते कार्यं तदादौ च समापने। सम्पूज्याम्बां कुमारींश्च पूजयेज्जपपूर्वकम्। भूताष्टम्यां नवम्यां च भौमे च नियतः पठेत्। सर्वान् कामान् अवाप्नोति नात्र कार्यविचारणा। श्रीमात्रे नमः। भूतारक्षः पिशाचाद्या वैरिणोदस्य वोऽपि च। पठ्यते अनुदिनं यत्र तद्गृहं न विसन्ति च। अब्धिसञ्चरणे पोते लङ्घुने गिरिरोहणे चित्तक्षोभे प्रसादे च विषादे वा पठेदिदम्। दुःस्वप्नदर्शने मार्गे विड्वरे कलहागमे यात्राकाले पठेदेतत् सर्वमाङ्गलिकागमे। निष्कामो वा सकामो वा पुरुषार्थप्रदं यतः त्रैवर्णिकः पठेदेतत् इतरः पठयेत् सदा। सौभाग्यं लभते नारी कन्या सर्वोत्तमं वरम् मृतवत्सा लभेत् पुण्यम् आयुष्मत्सन्ततिं शुभाम्। असूतिर्लभते सूतिं सुसूतिं कष्टसूतिका उदासीना लभेत् प्रीतिं पतिबालप्रियङ्करी न वैधव्यमवाप्नोति न सपत्नीं लभेत् क्वचित्। सुरूपा सुभगा धन्या विरहं नाप्नुयात् क्वचित्। च्यवद्गर्भवती या च दृढगर्भवती भवेत् वित्तापत्यपरिवारापतिमण्डितविग्रहा। सहस्रनामकं स्तोत्रं पठ्यते यत्र वेश्मनि ग्रहाः कालग्रहाः पीडां नैव कुर्वन्ति कर्हिचित्। यद्गृहे पूजितं ह्येतत् पुस्तकं वा सुभक्तितः शक्तितो हवनं कुर्यात् विघ्नस्तत्र विनश्यति। गर्भिणी श्रावयेन्नित्यं गर्भदोषान् निवर्तते। सूतिकायतने प्रोक्तं सूतिका बालसौख्यदम्। सर्वं मन्त्राधिकमिदं भक्त्या यः सर्वदा पठेत् श्रावयेत् पाठयेद्वापि सर्वत्र लभते जयम्। पुस्तकानि प्रदेयानि विप्रेभ्यो नवभक्तितः सोपचाराणि विधिना रेणुका तुष्टिहेतवे। पुत्रकामी शुभान् पुत्रान् धनार्थी विपुलं धनम् कन्यार्थी लभते कन्यां कुलशीलादिमण्डिताम्। विद्याकामो लभेद् विद्यां कवित्वं कविता प्रियः प्रज्ञातिशयमासाद्य समर्थो गन्धधारणे। मुच्यते निगडाबद्धः स्खलद्गीः स्पष्टवाग्भवेत् कामुकः काममाप्नोति भूपालं वशमानयेत्। कुष्ठापस्माररहितो ज्वररोगविवर्जितः रोगी रोगविनिर्मुक्तः शत्रुसङ्घाज्जयो भवेत्। शीतलो जायते वह्निर्विषं स्यात् अमृतोपमम्। शस्त्राण्युत्पलतां यान्ति पठनादस्य भक्तितः अन्धो दृष्टिमवाप्नोति बधिरः श्रुतिमान् भवेत्। मूको वाचालतामेति रेणुकायाः प्रसादतः रेणुकेत्येकनामेदं धर्मार्थकाममोक्षदम्। फलं नाम सहस्रस्य समर्थो वक्तुमस्ति कः। रेणुका स्मरणान्नूनं विषं न आक्रमेत्तनौ सर्वपीडोपशान्तिश्च सकलार्थसुखोदयः। नारायणश्रिया युक्तः सावित्री सहितो विधिः अहं भवानी सहितो रेणुकार्चनतोर्चिता। सर्वं यज्ञफलं तस्य पारायणफलं तथा साङ्गयोगफलं तस्य रेणुकायेन पूजिता। उच्यते बाहुमुद्धृत्य बहुनोक्तेन षण्मुख सेव्यते रेणुकायैसे सेव्यन्ते त्रिदशैरपि। इति श्रीपद्मपुराणे मायोपाख्याने रेणुका प्रस्तावे रेणुका प्रकृतिभावे शङ्करषण्मुखसंवादे शङ्करप्रोक्तं श्रीरेणुका सहस्रनामस्तोत्रं सम्पूर्णम्। एतत्फलं सर्वं सद्गुरुचरणारविन्दार्पणमस्तु। सहस्रनामस्तोत्रपारायणफलसिद्धिरस्तु। सर्वे जनाः सुखिनो भवन्तु। समस्त सन्मङ्गलानि सन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ओम शान्ति शान्ति शान्तिः। श्रीमात्रे नमः। ओम नमः शिवाय।